भवते सनेतावान् भवते योऽवोदकसहस्रेण यजते सवाञ्छितफलमवाप्नोति यस्साच्च समिद्भिर्यजते स सर्वं लभते स सर्वं लभायत्वा सिद्धवन्तो भवते कः लम्बोदरश्च विकटो विद्धराजो गणाधिपः धूम्रकेतुर्गणाध्यक्षो बालचन्द्रो गजाननः पादशैतानि नामानि यः पठेत् श्रुणादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते शुक्लाम् करधरम् विष्णुम् शशिवर्णम् चतुर्भुजम् प्रसन्नवदनम् ध्यायेत् सर्वविघ्नोपशान्तये अभीप्सितार्थमित्यर्थम् पूजितो यः सुरेरपि सर्वविघ्नच्छिदे तस्मै षडाधिपतये नमः सर्वेषु कालेषु समस्तदेशेषु वशेषु कार्येषु कथेश्वरेश्वरः सर्वस्वलोके भगवानजन्ममास्तु माङ्गल्याभ्यर्थये हरिः यत्र योगेश्वरकृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भोतिर्भ्रमाणे चर्मतिर्मम अनन्याश्चिन्तयन्तो मान्येजनापर्यपासते तेषाम् नित्याभियुक्तानाम् योगक्षेमम् वहाम्यहम् सर्वेष्वारम्भकार्येषु त्रयस्त्रिभुवनेश्वराः देवादिशन्तनस्तिद्धिम् ब्रह्मेशानजनार्दनाः सदेशकलकल्याणभाजनम् यत्र जायते पुरुषम् तमजम् नित्यम् व्रजामि शरणम् हरिम् सर्वदा सर्वकार्येषु नास्ति तेषामङ्गलम् येषाम् हृदिस्थो भगवान् मङ्गलायतनम् हरिः मङ्गलम् भगवान् विष्णुर्मङ्गलम् मधुसूदनः मङ्गलम् पुण्डरीकाक्षो मङ्गलम् करुणध्वजः यः शिवो नाम रूपात्
ಪದಕ್ರಂ ಸುದಿನಂತದೇವ ತಾರಾಬಲಂ ಚಂದ್ರಬಲಂತದೇವ ವಿದ್ಯಾಬಲಂ ದೈವಬಲಂ ತದೇವ ಲಕ್ಷ್ಮೀಪತೇ ತೇಭ್ಯಂ ಸ್ಮರಾಮಿ ಶ್ರೀಲಕ್ಷ್ಮೀನಾರಾಯಣಾಭ್ಯಾಂ ನಮಃ ಶ್ರೀ ಉಮಾಮಹೇಶ್ವರಾಭ್ಯಾಂ ನಮಃ ಶ್ರೀ ವಾಣಿಹಿರಣ್ಯಗರ್ಭಾಭ್ಯಾಂ ನಮಃ ಶ್ರೀ ಸೀತಾರಾಮಾಭ್ಯಾಂ ನಮಃ ಶ್ರೀ ಶಚಿಪುರಂದರಾಭ್ಯಾಂ ನಮಃ ಶ್ರೀ ಅರುಂಧತೇ ವಸಿಷ್ಠಾಭ್ಯಾಂ ನಮಃ ಓಂ ದುರ್ಗಾಯೈ ನಮಃ ಯಥಾಸಂಭವ ಮಹಾನ್ಯಾಸಪೂರ್ವಕ ಯಥಾಸಂಭವ ಕರಿಷ್ಯಾಮಹೇ.